नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमदा मेल्पत्तूर् नारायण भट्टपादेन विरचितात् श्रीमन्नारायणीयात् अजामिळोपाख्यानमिति 22तम शतकात् समुद्धृतः चतुर्थः श्लोकः अहमत्र पठामि। दुराशयस्यापि तदास्य निर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेदुर्भवदीय पार्षदाः चतुर्भुजा पीतपडा मनोहराः। अतः श्लोकस्य पदच्छेदः दुराशयस्य अभि तदास्य निर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरः अभिपेदुः भवदीय पार्षदाः चतुर्मुखाः पीतपडाः मनोरमाः। अनन्तरम् अन्वयः दुराशयस्य अभि तदास्य निर्गतत्वदीयनामाक्षरमात्रवैभवात् चतुर्भुजाः पीतपडाः मनोरमाः भवदीय पार्षदाः पुरः अभिपेदुः। अन्ते श्लोकस्य सारांशस्य दुर्मतिरपि मृत्युदेव किङ्करान् दृष्ट्वा भीतस्य अस्य वक्रात् निर्गतात् नारायणनामाक्षरवैभवात् अस्य पुरतः चतुर्भुजाः पीतपटयुक्ताः मनोहराः भवत् किङ्कराः आविर्बभूवुः। धन्यवादः।